इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रधानमन्त्री राष्ट्रिय डिजिटल स्वास्थ्य मिशन PMDHM इत्यस्य शुभारम्भं विधास्यति। प्रधानमन्त्री नरेन्द्रमोदी स्वकीये मन की बात इति कार्यक्रमे वर्षे एकवारं नदी महोत्सवं परिपालयितुं जनान् अध्यर्थितवान्। ह्यः प्रधानमन्त्री ओडिशायाः आन्ध्रप्रदेशस्य च मुख्यमन्त्रिभ्यां सह गुलाब चक्रवात स्थितौ चर्चां कृतवान्। अस्यां विकटस्थितौ केन्द्रपक्षतः सम्पूर्णं सहयोगं च समाश्वासितवान्। वित्तमन्त्री पदासीना निर्मला सीतारमणः उक्तवती यत् त्रिंशदुत्तर द्विसहस्र इस्वीयं वर्षं यावत् ट्रिलियन द्वय डॉलर परिमितस्य निर्यात लक्ष्यं भारतस्य बैंकानां अत्र महद्योगदानं भविष्यति। अपि च आईपीएल क्रीडा प्रतियोगितायां गतरात्रौ रॉयल चैलेंजर्स बेंगलोर दलेन मुंबई इंडियंस दलं 45 धावनांकैः पराजितम्। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य देशः ऐक्यभावनया युध्यते। संकटमिदं इदानीम् अपि पूर्णतो न दूरीभूतम्। अतः भवन्तः अपि अस्माभि सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु। मुखनासिकावरणं धारयन्तु, दैहिकदूरतां पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधम् अपि सावधानता अपि। प्रधानमन्त्री नरेन्द्रमोदी अद्य प्रधानमन्त्री राष्ट्रिय डिजिटल स्वास्थ्य मिशन PMDHM इत्यस्य शुभारम्भं विधास्यति। प्रारम्भिकस्तरे अस्य षट्सु केन्द्रशासित प्रदेशेषु क्रियान्वयनं भविष्यति। अस्य अभियानस्य घोषणां प्रधानमन्त्री अस्मिन् वर्षे स्वतन्त्रता दिवसस्य उपलक्ष्ये रक्तदुर्गात् कृतवान् आसीत्। प्रधानमन्त्री ह्यः निर्माणाधीन संसद भवनं गत्वा निर्माण प्रगतेः वीक्षणं कृतवान्। प्रधानमन्त्री होरैकस्य कालं तत्र यापितवान्। तेन निर्माण कार्ये संलग्नैः जनैः सह चर्चापि विहिता। नवीन भवनस्य कार्यम् अग्रिम वर्षस्य उत्तरार्धं यावत् पूर्णं भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी ह्यः ओडिशायाः मुख्यमन्त्रिणा नवीन पट्टनायकेन सह गुलाब चक्रवात स्थितौ चर्चां कृतवान्। प्रधानमन्त्री अस्यां विकट स्थितौ केन्द्रपक्षतः सम्पूर्णं सहयोगं समाश्वासितवान्। तेनोक्तं यत् अहं सर्वेषां सुरक्षायै प्रार्थयामि। आराष्ट्रं 60,85,00,000 जनाः कोविड रोधि सूच्यौषधं सम्प्राप्य नवमेकं कीर्तिमानं संस्थापितम्। स्वास्थ्यमन्त्रालयेन विज्ञापितं यत् ह्यः 42,00,000+ जनाः सूच्यौषधं स्वीकृतवन्तः। स्वास्थ्यलाभ प्राप्तवतां प्रतिशतता 97.77% संजाता। जर्मनीदेशे नवीन अधिपतेः चयनाय ह्यः मतदानं जातम्। प्रायः 16 वर्षाणि यावत् अस्मिन् पदे पदासीनायाः एंजेला मार्केलायाः उत्तराधिकारिणे इदं निर्वाचनं जातम्। पूर्वानुमानेषु उक्तमस्ति यत् सोशल डेमोक्रेट्स क्रिश्चियन डेमोक्रेटिक यूनियन इत्यनयोः मध्ये निकटवर्ती प्रतिस्पर्धा दृश्यते। वित्तमन्त्री पदासीना निर्मला सीतारमण उक्तवती यत् 43,00,000 इस्वीयं वर्षं यावत् ट्रिलियन द्वय डॉलर परिमितस्य भारतस्य निर्यात लक्ष्यम्। अत्र बैंकानां महद्योगदानं भविष्यति। प्रधानमन्त्री नरेन्द्रमोदी आगामि मासस्य प्रथमे दिनांके स्वच्छभारताभियानस्य अथ अमृताख्यस्य द्वितीयं चरणं समारप्स्यते। नगर आवास कार्य मन्त्रालयः सूचितवान् यत् आजादी का अमृत महोत्सवेति कार्यक्रमस्य अन्तर्गतं अधिदेशं विशिष्ट कार्यक्रमाः आयोक्ष्यन्ते। एतेषां कार्यक्रमाणाम् आयोजनम् अद्य आरभ्य अक्टूबर 3 दिनांकं यावत् प्रचलिष्यति। आईपीएल क्रीडा प्रतियोगितायां गतरात्रौ रॉयल चैलेंजर्स बेंगलोर दलेन मुंबई इंडियंस दलं 45 धावनांकैः पराजितम्। बेंगलोर पक्षतः ग्लेन मैक्सवेलः सर्वाधिकान् 45 धावनांकान् समर्जितवान्। इति वार्ताः।